सुप्रभातम्। सर्वेषां कृते स्वागतं व्याहरामि। प्रार्थनया ध्येयमन्त्रेण च आरम्भं कुर्मः। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वयं प्रतिवर्षं कार्तिकमासे गीताजयन्तीम् उद्दिश्य गीताप्रवचनम् आयोजयामः, यत्र समग्रस्य एकस्य गीताध्यायस्य प्रवचनं भवति। एतत् प्रवचनं संस्कृतभाषया भवतीति वैशिष्ट्यं वर्तते। अस्मिन् वर्षे वयं 12 पारायणं कुर्वन्तः स्मः। अस्य अध्यायस्य प्रवचनं श्रोतुम् अध्ययनं कर्तुं च उत्सुकाः स्मः। अद्य आरभ्य डिसेम्बर् मासस्य प्रथमदिनाङ्कपर्यन्तम् एषः कार्यक्रमः अनुवर्तते। प्रतिदिनं प्रातः 6:30 8:00 भवति। प्रवचनकर्ता आदरणीयः श्रीराममहादेवमहोदयः। श्रीराममहोदयः सम्प्रति संस्कृतभारत्याः अखिलभारत प्रशिक्षण प्रमुखः इति दायित्वं वहति। इदानीं प्रवचनं करोतु इति महोदयं प्रार्थये। ध्यानश्लोकं शृणुमः, अनन्तरं प्रवचनस्य आरम्भः भवति। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्।
सर्वेषां स्वागतं नमस्कारः। वयं भगवद्गीतायाः अध्ययनं नित्यजीवन भागभूतरूपेण कुर्वन्तः एव स्मः बहुभ्यः वर्षेभ्यः। विशिष्य उत्तरतमिळ्नाडुराज्ये गत 20 एषः गीता अध्ययन यज्ञः प्रचलन्नेव अस्ति। बहूनां कार्यकर्तॄणां नित्यजीवनस्य अध्ययनविषयः एव भगवद्गीता अस्ति। वयम् इदानीं 12 स्वीकृतवन्तः। अस्मिन् वर्षे यत् अखिलभारतीयम् अधिवेशनम् आसीत् तत्र अस्माभिः निश्चितमपि यत् वयं प्रतिदिनं गीतायाः श्लोकद्वयं पठामः, येन वर्षाभ्यन्तरे समग्रापि भगवद्गीता अधीता भवति इति। तदनुसारं वयम् आरम्भं कुर्मः। भगवद्गीतायां 12 भक्तियोगः, एषः एव अस्माकं विषयः। गीताध्ययनस्य भवति अयमपि कश्चन सम्प्रदायः, भक्तियोगतः आरम्भः इति। कारणद्वयम्। अयं कश्चन लघुः अध्यायः, सरलः अपि अध्यायः। कानि लक्षणानि सन्ति चेत् सत्सङ्गः यः प्राप्तः सः सफलः भवति इत्यपि अस्मिन् अध्याये विषयः। नो चेत् अनेकवर्षाणि गीतां पठति चेदपि न फलेत्। 4 अंशाः प्रमुखाः। एकं शास्त्रम्, द्वितीयं वक्तुः अनुभूतिः, तृतीयम् उपासना, चतुर्थः अंशः श्रोतुः पक्वता। एतदादाय भवति सफलता सत्सङ्गस्य। एते 4 अंशाः संयुक्ताः चेत् एतत् शास्त्रश्रवणं फलति। सम्प्रदायः इति अयमेव उच्यते। श्रवणं बहुप्रकारकं भवति। केचन औत्सुक्यवशात् शृण्वन्ति, किं वा अस्ति इति शृणुमः, पश्यामः इति। परन्तु वक्तुः श्रोतुः मध्ये किञ्चित् कनेक्षन् न भवति। श्रोतारः कस्मिन् मनोभावे सन्ति इत्यपि वक्ता न जानाति। प्रवचनम् इत्यस्य एषा एका समस्या भवति। लोके बहवः विषयाः सन्ति, एतदपि एकं भवतु इति न। जीवनस्य मुख्यं लक्ष्यम् इदमेव। तन्निमित्तम् एकं व्रतं ये कृतवन्तः तेषां कृते एकस्य अध्यात्मग्रन्थस्य श्रवणेन फलति इति अभिप्रायः। एष एव अस्य शास्त्रस्य विषये ऋषीणां कश्चन सामान्यः अभिप्रायः। वयमपि इदानीं शास्त्राध्ययनं गीताध्ययनं आन्लैन् माध्यमेन कुर्मः। अनिवार्यमपि अस्ति। चतुर्थः एकः यः हेतुः अस्ति
अहम् अस्मि। व्यक्तिः श्रोता, श्रोतुः प्रत्येकं जनस्य अन्तः विद्यमाना शक्तिः जागरणीया। गीतोपदेष्टुः या शक्तिः, सा शक्तिः अस्माकम् अन्तः अपि अस्ति। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानाम् अन्त एव च इति भगवान् उक्तवान्। केचन बहूनि वर्षाणि अतीतानि चेदपि समाने स्थाने एव तिष्ठन्ति। कारणं किम् इत्युक्ते सीरियस्लि न स्वीकृतम्। अर्जुनः अपि बहूनि शास्त्राणि अधीतवान्, बहु श्रुतवान्। युद्धभूमौ यदा आवश्यकता अभवत् तदा एव तस्य भगवतः पुरतः प्रणिपातः जातः। हे भगवन्, मां बोधयतु। तावत्पर्यन्तं श्रीकृष्णः अपि किमपि न उक्तवान् एव खलु। चित्ररूपेणैव अटति स्म। सख्युः सखेव पितृवत् तनयस्य सर्वम् इति पूर्वतने विश्वरूप दर्शन अध्याये अर्जुनः उक्तवान्। यदा कश्चन घट्टः सम्प्राप्तः, एतद् ज्ञानं विना मम आलम्बाय अन्यत् किमपि नास्ति इति भावः यदा प्राप्तः तदा अर्जुने कश्चन शिष्यः जातः। संस्कृत ज्ञानं नास्ति चेदपि पूर्वं शास्त्रश्रवण परिचयः नास्ति चेदपि दुःखं निवृत्तं भवेत् इति अस्ति वा? वास्तविकतया पिपासा अस्ति वा? फलत् अद्य बालाः भगवद्गीतां कण्ठस्थां कृत्वा फस्ट् प्रैस् प्राप्नुवन्ति। अष्टमाध्याये प्रथमस्थानं, नवमाध्याये प्रथमस्थानं। गतवर्षे अष्टमाध्यायः, अस्मिन् वर्षे नवमाध्यायः। तर्हि गतवर्षस्य अष्टमाध्यायं वदतु इत्युक्ते सः पूर्वतनवर्षस्य अध्यायः, सः तु समाप्तः। फस्ट् प्रैस् निमित्तं तत् टेक्निक् यदस्ति तत् अध्यात्मे न फलत्येव। अद्य अस्माकं श्रवणस्य प्रथमं दिनम् अस्ति। अतः श्रवणस्य तत् केन्द्रम् उद्घाटितं भवेत्। तस्याः श्रद्धाशक्तेः विषये एव वयम् अधुना अन्वेषणं कुर्मः। भगवान् उक्तवान्, अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् इति। प्रथमवारं वयं यदा एतं श्लोकं शृणुमः तदा मनसि एकं चिन्तनं भवति। अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम्। एतद् एक पेसिमिस्टिक् एटिट्यूड् खलु इति। वस्तुतः लोकः इत्युक्ते तदेकं यूनिवर्स् इति मात्रं न, तदेकं प्लेन् आफ् कान्शियस्नेस् अस्ति। काचित् भूमिका। जलपानं कदा विशिष्टं भवति? यदा पिपासा भवति तदा खलु। एवमेव विवेकेन वा पूर्वजन्म संस्कारेण वा यदा वयं तां स्थितिं प्राप्नुमः तदा अवगच्छामः यत् आत्मज्ञानेन एव शान्तिः, न तु कर्मकाण्डेन वा अन्य उपासनया वा इति। शास्त्राध्ययनं ये कृतवन्तः ते कीदृशाः सन्ति इति पश्यामः एव वयं। ते कदाचित् अभिमानिनः सन्ति, अहङ्कारिणः जाताः इति द्रष्टुं शक्नुमः।
मोक्षशास्त्रे वा वेदान्ते वा तेषाम् अरुचिमपि पश्यामः। मुमुक्षुत्वम् एतत् यदा भवति तस्य जनस्य पिपासा बुभुक्षा सा काचित् शक्तिरेव। आध्यात्मिकता इत्येषा एकं मैजिक् अस्ति। सा अन्तः जाता चेत् बहिः तदनुकूलतया कार्याणि भवन्ति एव। शिशोः उदाहरणं वदन्ति। शिशोः जननानन्तरं कदाचित् मातुः स्तन्यं यदा न भवति, दुग्धं यदा न भवति, तदा ज्येष्ठाः वदन्ति खलु, शिशुं सम्यक् रोदयतु। शिशुं सम्यक् रोदयति चेत् दुग्धं भवत्येव मातुः। अतएव अळर पिळ्ळ पाल् कुडिक्कुम् इति वदन्ति। रोदिति चेत् दुग्धं भवति। भगवानपि तदा एव लभ्यते। केवलं रोदनं नाम बाह्यं रोदनं न, आन्तरिकं किञ्चित् इन्सफिशियन्सि इति वदामः, अपर्याप्तताम् अनुभवामः। वास्तविकतया अपर्याप्तताम् अनुभवति। திருவாச்சகே மாணிக்கவாசகர் வததி, நானே பொய், என் நெஞ்சும் பொய், என் அன்பும் பொய், மம சர்வமபி அசத்தியமேவ, பக்திஹி அப்பி மம அசத்தியபூதா அஸ்தி, வினயேன் அழுதால் உன்னை பெறலாமே இத்யபி வததி. பஹிஹி ரோதிதி வா ந வா அந்தः சத்யஸ்ய நிமித்தம், भगवत् साक्षात्कारस्य निमित्तम्, आत्म साक्षात्कारस्य निमित्तं विद्यमानः तापः अन्तः भवति तर्हि सप्लै झटिति बहिः भवति। गुरुः आगच्छति, शास्त्रम् आयाति, उत्तमः ग्रन्थः लभ्यते, तदानीं तं ग्रन्थम् उद्घाट्य पश्यति चेत् तस्य अर्थः अपि भवति। पूर्वं गृहे सः एव ग्रन्थः भवति, तदेव पुस्तकं भवति, वयम् उद्घाट्य एव न पश्यामः। यावन्न अनुग्रहः साक्षात् जायते परमेश्वरात् तावन्न सद्गुरुं कश्चित् सच्छास्त्रं वापि नो लभेत् इति योगवासिष्ठस्य कश्चन श्लोकः। यावत् पर्यन्तं परमेश्वरात् साक्षात् अनुग्रहः न प्राप्यते तावत् पर्यन्तं सद्ग्रन्थं सद्गुरुं वयं न प्राप्नुमः एव। एतद् मम पितामहस्य पुस्तकं भगवद्गीता अथवा उपनिषत् नेत्रयोः पुरतः भवति, न पश्यामः उद्घाट्य। अथवा अस्माकं गृहे एवं कति पुस्तकानि सन्ति, अथवा उद्घाट्य पश्यामः चेदपि हन्त कोऽपि अर्थः एव न बुध्यते खलु। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम् इति वदति। यस्य स्वयं प्रज्ञा नास्ति तस्य शास्त्रपठनेन किं प्रयोजनं? तदा अपेक्षितं मुमुक्षुत्वम्। जातः मृतः कोऽपि विशेषः नास्ति। महापुरुषाणां सङ्कटं तदेव। एवमेव जीवनं गच्छति खलु इति। वयम् इदानीं विषयं प्रविशन्तः स्मः। पूर्वतनः अध्यायः विश्वरूपदर्शनयोगः, तस्य अस्य किञ्चित् सम्बन्धमपि पश्यामः। कः सम्बन्धः अस्ति, कथं रचितमस्ति? भगवान् विश्वरूपदर्शनयोगे किं कृतवान्? अर्जुनाय विश्वं दर्शितवान्, विश्वरूपं दर्शितवान्। वयमपि वदामः विष्णुसहस्रनामस्तोत्रे विश्वस्मै नमः इति। इदं हि विश्वं भगवान्। भागवतं वदति विश्वम् इत्यस्य धातुः कः? विश् धातुः। विश् नाम प्रवेशः। प्रवेशः कस्य? उपनिषत् वदति तत् सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्छत्यच्चाभवत्। भगवानेव सृष्टवान् प्रपञ्चम्, तदेव अनुप्राविशत्। भगवानेव सर्वरूपेण जातः।
सर्वरूपेण प्रविष्टः, परन्तु वयं न पश्यामः। वयं किं पश्यामः? प्रपञ्चं पश्यामः, लोकमेव पश्यामः। प्रपञ्चः दृश्यते, भगवान् न दृश्यते। भगवान् वदति एषः प्रपञ्चः न, एषः भगवान्। भगवान् दृष्टः चेत् प्रपञ्चः न दृश्यते, प्रपञ्चः दृष्टः चेत् भगवान् न दृश्यते खलु। रज्जुः दृष्टा चेत् सर्पः न दृश्यते, सर्पः दृष्टः चेत् रज्जुः न दृश्यते। अन्धकारे कश्चन गच्छति, मार्गे पतितां रज्जुं दृष्ट्वा कोलाहलं करोति, किं सर्पः सर्पः सर्पः। एकं करदीपं प्रदर्श्य वदति, तदा पुनः अवगच्छति। एवमेव अत्र संसारः दृश्यते, दुःखं दृश्यते। ज्ञानं प्राप्य पश्यति चेत् संसारः नास्ति, निर्वाणपदमेव अस्ति, भगवान् एव अस्ति। तिरुमूलर् तिरुमन्दिरम् इति ग्रन्थे वदति, वयं सर्वे श्रुतवन्तः, मरत्तिल् मरैन्ददु मामदयानै, मरत्तै मरैत्तदु मामदयानै इति। कश्चन बालः एकं गजं स्वीकृतवान्, चन्दन वृक्ष निर्मितः गजः। सः बालः तस्मिन् गजं पश्यति, समानमेव गजं कश्चन तक्षकः स्वीकृत्य यदा अवलोकनं करोति, तत्र सः विद्यमानं चन्दनांशं पश्यति। अतीव उत्तमः चन्दनवृक्षः खलु, चन्दनेन निर्मितः वृक्षः खलु। बालस्य दृष्टिः गजे, तक्षकस्य दृष्टिः चन्दनवृक्षे। चन्दनम् इति यदा दृश्यते तदा गजः न दृश्यते, गजः इति यदा पश्यति तदा चन्दनं न दृश्यते। एवमेव பரத்தை மறைத்தது பார்முதர் பூதம், பரத்தில் மறைந்தது பார்முதர் பூதமே इति वदति। एवमेव परं पञ्चभूतात्मकः प्रपञ्चः आवृणोति। सृष्टिः परस्य आच्छादनं करोति, पुनः आत्मा एव दृष्टा। यः आत्मानं जानाति तस्य आत्मानं विना अन्यत् किमपि न दृश्यते। आत्मा पुरस्तात्, आत्मा परस्तात्, आत्मा पृष्ठतः, आत्मोत्तरतः, आत्मैवेदं सर्वम् उपनिषद् वदति। अस्माकं स्थितौ, वयम् अस्माकं स्थितौ स्थित्वा पश्यामः चेत् प्रपञ्चः अस्ति, जीवनम् अस्ति, सुखं दुःखं सर्वम् अस्ति, कष्टमस्ति। तर्हि तस्य परिहारः कः? परिहारः प्रपञ्चे न प्राप्तुं शक्यते इति भगवान् एव उक्तवान्। न रूपमस्त्येह तथोपलभ्यते, नान्तो न चादिर्न च सम्प्रतिष्ठा इति उक्तवान्। संसारः इत्यस्य परिहारः कः? आत्मन्येव परिहारः, स्वरूपे एव परिहारः। अहं शुद्धम् आत्मस्वरूपम् इति बोधः यदा भवति, प्रपञ्चोऽपि आत्मस्वरूपेण भवति। प्रपञ्चः स्वस्मात् भिन्नः, अन्यः न। ज्ञाता ज्ञेयं सर्वमपि ब्रह्मस्वरूपतया प्रकाशते। तत्र निवृत्तिः अस्ति। वयं मन्दं मन्दम् आरम्भं कुर्वन्तः स्मः, किञ्चित् क्षमया एव श्रोतव्यम्। भगवान् अर्जुनाय विश्वरूपं दर्शितवान्। भागवते भगवान् ब्रह्मदेवम् उपदिशति। सृष्टिपूर्वं भगवान् ब्रह्माणं वदति, हे ब्रह्मदेव, अत्र सृष्टिः इति किमपि नास्ति, अहम् एकः एव अस्मि। भगवान् वदति। अद्वैत ज्ञानोपदेशं कृत्वा ब्रह्माणं भगवान् वदति, भवान् इदानीं ज्ञानं प्राप्तवान्, इतः परं सृष्टिं करोतु, सृजतु। अहमेवासमेवाग्रे नान्यद्यत् सदसत् परं पश्चादहं यदेतच्च योगशिष्येत सोऽस्म्यहम्। भगवान् वदति, त्रिषु अपि कालेषु अहमेव अस्मि इति सम्यक् ज्ञात्वा
सृष्टिः इति भवदीयं स्वधर्मं करोतु अभिमानं विना करोतु एतत् समग्रं विश्वं भगवत् स्वरूपं परमात्म स्वरूपम् इति अर्जुनं भगवान् प्रत्यक्षतया दर्शितवान्। पश्यतु, उपदेशः ज्ञानम् इत्येतद् उभयमपि मिस्टिकल एक्सपीरियंस अपेक्षयापि स्थायी एव। बहु वैचित्र्यं भासेत। अर्जुनः विश्वरूपं दृष्ट्वा भीतः, तम अनुभवं स्वांशीकर्तुं विद्यमाना पक्वता नासीत् इत्यतः भीत प्रणम्य, यतः अर्जुनः किं कारणं, किमर्थं भीतः? पुरतः भगवान् अस्ति, कृष्णः सखा इति रूपेण अस्ति, किमर्थम् अर्जुनस्य भयं? कारणं वदन्ति। अर्जुनः पृथक् व्यक्तिरूपेण स्थित्वा अहम् एक पृथक् व्यक्तिः अस्मि, एतत् रूपं पश्यामि इति स्थितौ स्थित्वा भगवतः उग्रं रूपं पुरतः पश्यति। सौम्यं रूपं पर्याप्तं, विश्वरूपं मास्तु इति अर्जुनः वदति। तदा भगवान् वदति, भवतः आनुकूल्यं कल्पयितुमेव अहम् एतत् रूपं दर्शितवान्। देवाः अपि अस्य दर्शनकाङ्क्षिणः। भगवान् वदति, सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। हे अर्जुन, देवाः एतद् रूपं द्रष्टुम् इच्छन्तः सन्ति रे। शिवानन्दलहर्यां शङ्कराचार्यः वदति, दीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैः स्थिरं प्रार्थितां शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु। हे भगवन्, मह्यं दीक्षां चाक्षुषीं दिश योग्य प्रकारेण प्राप्यते चेत् अर्जुनस्य इव भयं न भवति। हरिनाम कीर्तनं तस्मिन् ग्रन्थे वदति, विश्वरूप दर्शनमेव यातोन्नु काण्पततु नारायण प्रतिमा, यातोन्नु केळ्पततु नारायण श्रुतिगळ, यातोन्नु चैवततु नारायण अर्चनगळ, यातोन्निदक्के हरिनारायणाय। यद्यद् दृश्यते सर्वं नारायण रूपं, यद्यद् श्रूयते सर्वं नारायणस्य श्रुतिः शब्दः, यद्यद् क्रियते तत्सर्वं नारायण अर्चना, एतत् सर्वमपि नारायण रूपमेव। अहमेव विश्वतनु हरिनारायण। एഴുത്തച്ഛन् वदति, अहमेव विश्वतनुः इति। यतः एतत् ज्ञानेन सम्प्राप्तम्। श्रवण मनन निधिध्यासनादिभिः वासनाक्षयद्वारा साक्षात्कार रूपेण प्राप्तिः भिन्ना, योग शक्ति द्वारा गुरुः यद् दर्शयति तद् भिन्नम्। आत्मसात्करणी यावत् आत्मसात्करणं न भवति तावत् पर्यन्तं भयमेव भवति, न तिष्ठति। कृपाकारणेन लब्धं तिष्ठेत्। अर्जुनं भगवान् योगशक्त्या दर्शितवान्। मम मास्तु इति अर्जुनः उक्तवान्। एष एव अनुभवः नरेन्द्रनाथ दत्तस्यापि आसीत्। श्रीरामकृष्ण परमहंस यदा प्रप्रथमं नरेन्द्रं दृष्टवान्, तं स्पृष्टवान्, तस्य विश्वं भ्रमति स्म। मम पिता माता एते सर्वे कुत्रचित् लीनाः जाताः, मम एषः अनुभवः मास्तु मास्तु इति सः क्रन्दनं कृतवान्। तदा श्रीरामकृष्ण परमहंसः, पर्याप्तम्, इदानीम् अग्रे भवता करणीयानि कार्याणि समाप्य भवते एताम् अहं पेटिकाम् उद्घाट्य पुनः दास्यामि, इदानीं मास्तु। भवतः बहु तपः बहु कार्य अनन्तरं भवते दास्यामि, कालम् उद्घाट्य भवते ददामि इति श्रीरामकृष्ण परमहंसः उक्तवान्। तदा भवान् स्वच्छन्दतया सर्वं जगत् भगवद्रूपं द्रष्टा दृश्यं वस्तु दर्शनम्, एतत् त्रिपुटी इति वदन्ति। एतत् सर्वम् अतीत्य विद्यमानां ताम् अद्वैतस्थितिं प्राप्नोति चेत्
कश्चन व्यवहारं प्रवृत्तिं वा कर्तुं न शक्नोति। अव्यवहार्यमस्ति तत्पदम्। श्रीरामकृष्णपरमहंसः नरेन्द्रनाथं वदति, भवता लोके बहु कार्यं करणीयमस्ति इत्यतः अधुना अहं तत्सर्वं कीलयित्वा स्थापयामि, अनन्तरम् उद्घाटयामि। कीलनम् उद्घाटनम् इत्यस्य तात्पर्यं किम् इत्युक्ते, आरम्भे यदा प्रदर्शितं तदा नरेन्द्रनाथस्य स्वीकरणस्थितिः नासीत्। अधुना या स्थितिः अर्जुनस्य अस्ति। कारणं किं? तत्र कश्चन मूलदोषः अस्ति। ये बहु श्रवणं कृतवन्तः ते अवगच्छन्ति किं कः दोषः इत्युक्ते लघुदोषः एव। कः दोषः? अहमस्मि इत्येव, अन्यत् किमपि न। अहम् एकः जनः अस्मि इति एकः भ्रमः अस्ति खलु, स एव दोषः। एतदेव बेसिक् एरर्। अत्र स्थित्वा एव ईश्वरः प्राप्तव्यः, ज्ञानं प्राप्तव्यं, साक्षात्कारः प्राप्तव्यः इति संसारनिवृत्तिः भवेत् इति च इच्छा। मम सुखमस्ति कष्टमस्ति इति भासेत खलु, तस्य मम। वयं ह्यः रात्रौ शयनं कृतवन्तः किल? शयनसमये सुखेन निद्रा प्रथमं भवति वा? न, बहुविधानि चिन्तनानि मनसि भवन्ति। मम जीवने विद्यमानाः समस्याः, कार्यालये समस्याः, कुटुम्बकष्टानि, एतावत्यः समस्याः सन्ति खलु, कथं परिहरामि कथं परिहरामि, कोऽपि परिहार उपायः एव न स्फुरति खलु इति एवम् आलोचनां कुर्वन् कश्चन निद्रां कृतवान्। निद्रापर्यन्तं बहूनि चिन्तनानि। निद्रा यदा प्राप्ता तदनन्तरं कापि समस्या अस्ति वा? नास्ति। किमपि दुःखमस्ति वा? नास्ति। यतः यस्य समस्या सः जनः तत्र नास्ति। सः यदा गतः समस्या सर्वापि गता खलु। प्रातःकालः इदानीम् अद्य जातः, यदा भवति तदा पुनः उत्थानं भवति, पुनः पूर्वदिनस्य सर्वाणि मित्राणि, चिन्तनमित्राणि आगच्छन्ति, पुनः समस्याः, दुःखं, क्लेशः, कष्टम्। अन्तर्यामी भगवान् अस्मभ्यम् एकं लघु रेवलेशन् दत्तवान् अस्ति। एतासां समस्यानां विषये चिन्तनकर्ता अहं, मम समस्याः उभयमस्ति खलु। एतद्वयमपि समुद्रस्य उपरि भागे विद्यमानं चिन्तनमेव। अहं गतः चेत् समस्यापि गता। सः समुद्रः शान्तिस्वरूपः, सुखस्वरूपः एव। एतद् अवगमनं भवति वा? अवगन्तुं प्रयत्नं कुर्मः। एतद् अवगतं चेत् कार्यं समाप्तम्। अहम् एकः तत्र भूत्वा भावनां करोमि। शयानः एव मम जीवन समस्यानां परिहारम् अन्विष्यामि अहम्। अथवा आध्यात्मिक समस्या वा भवतु, अहम् ईश्वरं न प्राप्तवान् खलु, साक्षात्कारं न प्राप्तवान् खलु, यत्किमपि भवतु, किमपि एकं कार्यं किमपि चिन्तयन् विषीदति। विषीदन्नेव यदा सुप्तः भवति, दुःखकर्तापि तत्र नास्ति, दुःखमपि नास्ति, सर्वं लीनं कुत्र? कुत्रापि हृदयस्थाने, अधिष्ठाने। एषा व्यक्तिः तदीयाः समस्याः सर्वाः, तदीयाः प्रपञ्चाः सर्वं विलीनं जातम्। सुखमात्रः अनुभवः अवशिष्टः। तस्मिन् अनुभवे दुःखानि सन्ति वा? एकवारम् आलोचनं कृत्वा पश्यतु। समस्याः सन्ति वा? परन्तु वैचित्र्यं नाम वयं तस्य अनुभवस्य किञ्चिदपि प्राधान्यम् आदत्वा प्रातः यदा उत्तिष्ठामः, एषः अहम् इत्युच्यमानः सिम्पल् पेट्टि पर्सनालिटी पुनः जागृतः भवति। जागृतः सन् मम दुःखं न समाप्यते, कष्टं न समाप्यते इति पुनः वयं प्रलपनस्य आरम्भं कुर्मः एव खलु। इदानीं भगवान् अर्जुनं वदति, यस्मिन् अधिष्ठाने भवतः सर्वाः समस्याः असङ्गताः, दुःख संयोग वियोगः जातः,
चित्तवृत्तयः यत्र सर्वाः अस्तङ्गताः शान्तं सुखं हृदये लीनं जातं तत् अधिष्ठानमेव आत्मा तदेव भवतः स्वरूपम् इति वदति। तत् कुत्र अस्ति? अस्माकं केन्द्रस्थाने अस्ति। समस्यापरिहारकं केन्द्रम् एकम् अस्माकम् अन्तः एव अस्ति, कुत्रापि बहिर्नास्ति। एषा अभिमानवृत्तिर्यदा विलीयते तदा तत्र प्रपञ्चः नास्ति, अहं त्वम् इति प्रतीतिः नास्ति। तस्मात् केन्द्रस्थानात् एव एषः अहङ्कारः च उद्भवति। सर्वैः निदानं जगतः अहमश्च वाच्यः प्रभुः कश्चित् अपारशक्तिः चित्रे अत्र लोक्यञ्च विलोकिता च पटः प्रकाशोऽपि अभवत् स एकः। इतोपि स्पष्टतया वक्तुमेव न शक्यते। सर्वैर्निदानं दृश्यमानानां सर्वेषाम् अधिष्ठानरूपेण विद्यमानम्। जगतः द्रष्टुः मम च समस्याः अस्तङ्गच्छन्ति। ततः उद्भवति तस्मिन् स्थाने काचित् अनिर्वचनीय शक्तिः। सा शक्तिः एव एषः अहं मया दृश्यमानः प्रपञ्चः, तत्रत्याः व्यवहाराः इत्येतत् सर्वम्। एष एव युक्तिविचारः। एतत् अङ्गीक्रियते तर्हि एतत् विश्वं भगवत् स्वरूपमेव। एतत् स्वीकरणाय भक्तिः अस्ति चेत् पर्याप्तम्। दृश्यमानं द्रष्टा इत्येतत् सर्वमपि भगवान् एव, सर्वमपि आत्मस्वरूपमेव। चित्तवृत्तयः सर्वाः अपि आत्मस्वरूपाः एव। सत्त्वगुणः आत्मस्वरूपं, सर्वमपि आत्मस्वरूपं। रजोगुणं, तमोगुणं सर्वमपि। यतः आत्मतः भिन्नम् एकं वस्तु अपि नास्ति इति तत्त्वनिश्चयः जायते चेत् तस्य जनस्य अनुभवः ज्ञानेन प्राप्यमाणं विश्वरूपदर्शनम्। तदा भयस्य किमपि कारणं नास्ति। विश्वं पश्यन्नेव उद्घाटितनेत्रः सन्नेव व्यवहरन्नेव भगवत् दर्शनं प्राप्नोति सः भक्तः। एतद् भगवान् एव। इदानीं स्तम्भे भगवान् अस्ति वा इति प्रश्नः कस्य? हिरण्यकशिपोः। विचित्रः प्रश्नः। प्रह्लादस्य उत्तरम् अत्र स्तम्भः एव नास्ति, भगवान् एव अस्ति। द्वौ अपि एकस्मिन्नेव स्थाने तिष्ठतः, पितापि पुत्रोऽपि। द्वौ अपि पश्यतः, द्वौ अपि वदतः। दर्शनं भिन्नम्। इदानीं चर्चा भवति खलु, तमिळ् श्रेष्ठं वा संस्कृतं श्रेष्ठं वा, का भाषा श्रेष्ठा भाषा? तमिळ्, तेलुगु, कन्नडं, मराठी इति किमपि नास्ति। संस्कृतम् एकमेव अस्ति। एतदेव दर्शनं नाम। हिरण्यकशिपोः निमित्तमेव भगवान् स्तम्भे विशेषरूपेण आविर्भूतः। प्रह्लादस्य दर्शनं कीदृशम्? त्वं वायुः अग्निः आवनिः वियत् अम्बु मात्राः प्राणेन्द्रियाणि हृदयं चित् अनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् सर्वमपि त्वमेव। पंचभूतात्मकमिदं विश्वमपि त्वमेव। वास्तविकतया विद्यमानं विश्वरूपदर्शनं प्रह्लादः प्राप्तवान्। अत्र अर्जुनं भगवान् दर्शितवान्। इतः परं वास्तविकतया सः अनुभवः आवश्यकः चेत् भगवान् वदति हाइएस्ट स्पिरिचुअल एक्सपीरियंस। नेत्रम् उद्घाटितमेव अस्ति, व्यवहारः प्रचलन्नेव अस्ति, सर्वं प्रचलति। अस्माकं प्रश्नः सः एव, भगवद् अनुभवः कथं प्राप्तव्यः? संसारबाधा न स्यात्। प्रारब्ध जीवनं यदा प्रचलति तदा एव कथम् एतत् साधयामि? विश्वरूपदर्शनम् इत्युक्ते संसारः एव।
भगवान् अर्जुनाय एकप्रकारेण दर्शितवान्, अस्माकं तु विभिन्नप्रकारेण। अर्जुनः किं पश्यति? स्वस्य पुरतः घोरं युद्धं पश्यति। वयं तु किमपि किमपि पश्यामः अस्माकं पुरतः, अर्जुनः एकं युद्धमेव पश्यति। चित्रेऽत्र लोक्यञ्च विलोकिता च पटः प्रकाशोऽपि अभवत् स एकः। द्रष्टा दर्शनं स्क्रीन् सिनेमा सर्वम् एकमेव प्रकाशः, एकः प्रकाशः एव, एकं वस्तु एव सकलरूपेण विद्यमानम् इति एषा अनुभूतिः कथं साध्यते इति प्रश्नः क्रियते। तर्हि भगवान् वदति वेदाध्ययनेन तपसा भवान् एताम् अनुभूतिं प्राप्तुं शक्नोति वा, शक्नोमि वा इति पृच्छति चेत् वेदे पूर्वभागे कर्मकाण्डे यागः यज्ञः इत्यादीनि सन्ति बहूनि कार्याणि। सः कश्चन संसारः तदपि अन्तः प्रविशति। भगवान् वदति नाहं वेदैः इति। तर्हि तपः करोमि वा? हिरण्यकशिपुः अपि तपः कृतवान्, हिरण्याक्षः अपि तपः कृतवान्, रावणः तपः कृतवान्, कुम्भकर्णः कृतवान्। न तपसा न दानेन। क्रियादेयं धियादेयं संविदादेयम् अतीव काम्प्लेक्स् विषयः दानं। यतः दानमिव अभिमानकारकं कार्यम् अन्यत् नास्ति। हस्ते दातुं यस्य किमपि नास्ति सः भवति सन्यासी। सन्यासी चेत् तदेव। अतः अतीव जागरूकता भवेत् दाने। तेन दानं भगवत् साक्षात्कारकारकं भवेत् इति वक्तुं न शक्यते इत्यपि भगवान् वदति। दानं यज्ञरूपेण करणीयं, न दानेन, न च युज्यया। यागं करोमि वा? दक्षः महायागं कृतवान्, शिरश्छेदनं कृत्वा होमं कृतवान्। तर्हि एवं विधः द्रष्टुं दृष्टवान् असि मां यथा। भवान् विश्वरूपं दृष्टवान् खलु? तद् यथावत् द्रष्टव्यं चेत् एक एव उपायः अस्ति अर्जुन। भगवान् वदति भक्त्या तु अनन्यया शक्यः अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। पूर्वतन अध्यायस्य पूर्वश्लोकः भगवान् त्रीणि कार्याणि उक्तवान्। एकं ज्ञानेन द्रष्टव्यं, शास्त्राचार्य उपदिष्ट ज्ञान सहिततया विद्यमानं दर्शनं, तच्च दर्शनं स्वस्मात् भिन्नं न स्यात्। एवं ज्ञानेन प्रवेष्टुं शीलं सर्वात्मभावः, ज्ञातुं द्रष्टुं प्रवेष्टुं त्रीणि कार्याणि। गुरुमुखतः एतत् तत्त्वं ज्ञात्वा दृष्ट्वा मोक्षमार्गं प्रविशति। ओङ्गि ओडुङ्गि ओण्डुदल् तदा एव पूर्णता सिद्ध्यति। 11 अध्याये अन्तिमे भगवान् वदति अनन्यभक्त्या इति। साधना भक्तिः इत्येकमस्ति। इदानीं नामजपं करोति, भागवतं पठति, भगवद्गीतां पठति, श्रवणं कीर्तनम् इत्यादिकं करोति। साधना भक्तिः। अनया साधना भक्त्या चित्तं शुद्धं भवति। तर्हि विशुद्धे चित्ते आत्मज्ञानम् उदेति। तदा एव पराभक्तिः भवति। अग्रिमं ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। आत्मस्वरूपतया एव भगवन्तं पश्यति। साधना भक्तितः पराभक्तिः इति भगवान् वदति। स्वस्य यथार्थस्वरूपतया एव सः भगवन्तं पश्यति। तदेव ज्ञातुं। गीतायां भगवान् भक्तिं डिफैन् न कृतवान् एव। भक्तेः कृते एकं विशिष्टं डेफिनिशन् भगवान् न दत्तवान्। ज्ञानिनः साक्षात्कारानुभवः पराभक्तिः इति भगवान् वदति। भक्तस्य लक्षणम् अग्रे 12 अध्याये वदिष्यति। परन्तु इयमेव भक्तिः इति भक्तिसूत्रे नारदः यथा विवृतवान् तथा भगवान् न उक्तवान्।
हे अर्जुन अनन्यभक्त्या मां ज्ञातुं शक्नोति इति। तर्हि अनन्यभक्तिः का? आत्मरत्यविरोधेनेति शाण्डिल्यः इति शाण्डिल्यमहर्षिम् उद्धरन् नारदः नारदभक्तिसूत्रे यद् वदति, आत्मतः अन्यरूपेण विद्यमाने कस्मिंश्चिदपि वस्तुनि मनसः अप्रवृत्तिर्नाम अनन्यता। एकक्षणम्। अन्याश्रयाणां त्यागः अनन्यता इत्येतत्। भगवतः ऋते अन्यत् सर्वं परित्यक्तम् इत्यर्थः। भगवान् तु बाह्यः कश्चन वस्तुविशेषः इति न, भगवान् अन्तर्यामी। आरम्भे एकं बाह्यं रूपं स्यात्, परन्तु क्रमेण तस्य अन्तर्यामिनः ध्वनेः श्रवणस्य सामर्थ्यं वर्धनीयम्। भगवता सह सम्बन्धवर्धनस्य सामर्थ्यं वर्धते। एवम् आन्तरिकवस्तुनः आश्रयस्य नाम एव अनन्यभक्तिः। बहिः किमपि विद्यमानं वस्तु मास्तु। रमणाश्रमे अण्णामलैस्वामी इति सः 16 वर्षाणि निरन्तरं कन्स्ट्रक्षन् कार्यमेव कुर्वन् आसीत्। भगवान् तस्मै क्षणमपि ध्यानस्य कृते समयं न दत्तवान्। सः अपि वारं वारं पृच्छति, अनुमतिः न भवति स्म। 16 वर्षेभ्यः परम् आश्रमस्य पृष्ठतः विद्यमाने पलाकोत् इति स्थाने गत्वा भवान् वसतु इति भगवान् उक्तवान्। वासानन्तरं भगवतः दर्शनमपि न भवति स्म। तेन मार्गेण गमनमपि भगवान् स्थगितवान्। रमणमहर्षि न दृश्यते खलु इति रुदितवान् अण्णामलैस्वामी। तदा रमणमहर्षि वदति, भवान् नास्तिकः वा? एतत् श्रुत्वा तस्य आश्चर्यं जातं। किमर्थम् एषः मां नास्तिकः इति वदति? आत्मतः अन्यरूपेण विद्यमानम् एकं वस्तु द्रष्टुं यः इच्छति सः नास्तिकः इति उक्तवान्। सर्वेषां कृते भिन्न भिन्न उपदेशः। भगवान् वदति, सर्वम् अस्मान् उपेक्ष्य गच्छति, दुःखाय एव कल्पते सर्वम्। एवं यः अन्यस्य कस्यचिदपि आश्रयं न करोति सः अनन्यभक्तः। इष्टदेवता भक्ति समयेपि एका अनन्यभक्तिः अस्ति। अहं कृष्णमेव भजामि, अहं कृष्णमेव पूजयामि, अन्यं कमपि न पूजयामि, अहं शिवमेव पूजयामि, देवीमेव पूजयामि इति कुर्वन्ति। आत्मस्वरूपतः अन्यरूपेण विद्यमाना देवता एकदिनम् एतम् उपेक्ष्य गच्छति। एकदिनं भवान् भगवद्गीताम् उद्घाटयति, पठितुं नेत्रे शक्तिर्न भवति, श्लोकं पठितुं मनसि चिन्तनं न भवति। गुरुदेवतात्मा इति वदन्ति। देवता किं करोति? गुरुमेव पुरतः आनयति। भवतः सुषुप्त्यवस्थायामपि यद्वस्तु सिद्धमस्ति तदेव भगवतः स्वरूपं, तदेव आत्मा इति गुरुः वदति। स्वरूपनिष्ठं करोति एतं जनं गुरुः। आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः इति। अनन्ये स्वरूपे यदा चित्तं रमते तदा अनन्यता। यदेव अनन्यभक्तिः। भक्त्या तु अनन्यया लभ्यः इति भगवान् यद् उक्तवान्। एवं ज्ञातुं द्रष्टुं प्रवेष्टुम् इत्युक्ते समाधिस्थितौ तस्य अनुभवः। जानाति, ग्लिम्स् प्राप्नोति, पुनः सः अनुभवः नित्यनिरन्तरतया भवति। तत् समाधिसुखमेव प्रवेशः न, आत्मबोधः एव समाधिः। सा मनसः काचित् स्थितिः न, गुरूपदिष्टं ज्ञानम् अपरोक्षानुभवरूपेण जातं, दृढं जातं। तत्त्वात्मबोध एव समाधि। निर्विकल्पा प्रज्ञा यदा हृदये भवति तदा एव पूर्णः भवति। एतावदुक्त्वा भगवान् अग्रिमस्य अध्यायस्य एकं प्रारम्भं दत्तवान्। अर्जुनः वदति, हे कृष्ण, एतत् सर्वं सम्यगेव। लोके यदा जीवामः तदा अस्माभिः बहूनि कार्याणि करणीयानि,
बहूनि कर्माणि करणीयानि, व्यवहारः कर्तव्यः। एतादृशे प्रसङ्गे नेत्रं निमीलयतु इति वदति चेत् किमपि न बुध्यते एव, ध्यानं न शक्यमेव भवति। तदा किं वा करवाणि? हे अर्जुन, भगवान् वदति यत्र भवान् अस्ति ततः प्रारम्भं करोतु। तदेव वदति मत्कर्म कृत् मत्परमः भवतु। एकम् अध्यवसायं करोतु, मत्कर्म कृत् मत्परमः भवतु। दुराचारः चेदपि मम भगवान् आवश्यकः इति यः निश्चयं करोति पर्याप्तं तस्य भगवान् भवति। भगवान् कः, आत्मसाक्षात्कारः नाम कः इति न जानाति चेदपि चिन्ता नास्ति। सः निश्चयः एव मत्परमः, अहमेव परमः, भगवान् एव लक्ष्यम्। तदेव अन्तिमश्लोके 11 अध्याये वदति मत्कर्म कृत् मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समाप्नोति पाण्डव। एवमेव विश्वरूपदर्शनस्य समापनं करोति। कर्माणि सर्वाण्यपि भगवदर्पितानि करोति। भगवानेव जीवनस्य परमं लक्ष्यम्। प्रेम प्रियं भगवती एव। अन्येषु वस्तुषु सङ्गः नास्ति, केनापि सह वैरबुद्धिः नास्ति, घृणा नास्ति, निर्वैरः, मात्सर्यमेव नास्ति। भगवतः आकर्षणाय एकं मुख्यं कार्यं निर्वैरिता। द्वेषः अन्तः भवति तर्हि समाधानं कथं भवेत्? तादृशस्य भक्तस्य पादधूल्या अहम् आत्मानं शुद्धीकरोमि इति भगवान् वदति। निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनं एवं सः वदति। अनुव्रजामि अहं नित्यं पूयेयेति अङ्घ्रिरेणुभिः। अहम् आत्मानं शुद्धीकरोमि तस्य पादधूल्या, तादृशस्य भक्तस्य पादधूल्या। विश्वरूपं प्रदर्श्य अन्तिमे भगवान् वदति, हे अर्जुन, सर्वाणि भवतः कर्माणि मयि समर्पयतु, मत्परमः भव। अहमेव भवतः जीवनलक्ष्यं भवेयम्, अन्यत् सर्वं नश्वरं, सङ्गवर्जितः। कुत्रापि सङ्गः नास्ति। लोके यत्किमपि सम्भवतु नाम मम अन्यत् किमपि न अपेक्षितं। भगवान् वदति, हे पाण्डव, तादृशः सः माम् एति, अहं तं मम समीपम् आनयामि। अत्र भगवान् कामपि स्पेशल् साधनां न उक्तवान् एव। पश्यतु, तदपि एकं वैशिष्ट्यम्। अस्माकं प्रारब्धं यावत् उग्रं चेत्, वयं कुत्रापि पतिताः चेदपि अन्तः एकं लघुदीपं ज्वालयतु। केचन तादृशस्थितौ सन्ति, जपं कर्तुं न शक्नुवन्ति, ध्यानं कर्तुं शक्नुवन्ति, सन्ध्यावन्दनं कर्तुं न शक्नुवन्ति। अहं कथं सन्ध्यावन्दनं करोमि? रात्रौ 9 शिफ्ट् आरम्भः, प्रातः 5 गृहम् आगत्य निद्रां करोति। मम दिवासमयः इत्युक्ते अत्रत्य रात्रिः। रात्रौ 9 प्रातः सन्ध्यावन्दनं, रात्रौ 12 माध्याह्निकं सन्ध्यावन्दनं, प्रातः रात्रि सन्ध्यावन्दनम्। एषा अस्ति तस्य स्थितिः। एवमेव प्रचलति मम कार्यं। जपस्य कृते समयः नास्ति, ध्यानाय समयः नास्ति, पूजायै समयः नास्ति। वयं कथं जपामः? सङ्गणकं पुरतः पश्यन्तः भवामः, मनः तत्रैव गच्छेत्, श्रद्धा तत्रैव भवेत् इति अपेक्षा अस्ति, बुद्धिः तत्रैव योजनीया अस्ति। तर्हि कथम् अहम् अत्र श्रद्धां करोमि? तदा भगवान् वदति, एकं कार्यं करोतु। भवतः कर्मणः आरम्भात् पूर्वं यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् इति कर्म मयि अर्पयतु इति। एवं कर्म अर्पयामि। एकः बुद्धभिक्षुः आसीत्। सः भिक्षुः पूर्वं शैवः आसीत्, शाक्यनायनारि।
कन्वर्षन् पूर्वकालेपि आसीत् बौद्धभिक्षुः जातः बुद्धमठे बुद्धविहारे अधिपतिः जातः सः बहवः शिष्याः सन्ति बौद्धमतं दक्षिणदिशि क्रूरव्यवहारं करोति स्म तदानीं कोऽपि बुद्धमतं त्यक्त्वा बहिर्गच्छति चेत् ते मारयन्ति स्म तादृश्यां स्थितौ अस्य अन्तस्थात् शिवभक्तिः प्रवहति स्म बुद्धभिक्षुः रात्रौ स्वप्ने शिवः अन्तः शिवनाम उद्भवति हृदये शिवभावः परन्तु पूजां कर्तुं न शक्नोति ध्यानं कर्तुं भक्तिं कर्तुं न शक्नोति एते मारयन्ति अन्तः विद्यमानं सर्वं कुत्र गच्छति मध्ये एकं विनोदं वदामि एकः जनः क्रिश्चियन् जातः परन्तु बहुकालं चर्च् न गच्छति स्म तदा मध्ये चर्च् फादर् गृहीत्वा तं पृष्टवान् हे भवान् क्रिश्चियन् जातः परन्तु चर्च् न आगच्छन्नेव अस्ति खलु भवान् विस्मृतवान् वा येषु क्रिस्तं सः झटिति उत्तरं दत्तवान् शिव शिव कथमहं क्रिस्तं विस्मरामि आगच्छामि शिव शिव इत्येव वदति एवम् एतस्य अन्तः अपि शिव शिव इत्येव प्रचलति बुद्धविहारस्य पुरतः एकं शिवलिङ्गम् आसीत् तत् पश्यति चेत् एतस्य मनसि पुष्पं स्वीकृत्य अर्चना करणीया इति इच्छा भवति उपायः एव नास्ति तत् किमपि क्रियते तर्हि एते संहारं करिष्यन्ति मारयन्ति किं करोति गमनागमनमार्गे शिलाखण्डं स्वीकृत्य शिवलिङ्गस्य उपरि क्षिपति स्म किं क्षिपति इति मुख्यं न अन्तः तद् भगवते सः पुष्परूपेण समर्पितम् पुष्पम् इति भावनया गमने एकं शिलाखण्डं क्षिपति पुष्पम् इति भावनया आगमनसमये एकं शिलाखण्डं क्षिपति भगवान् प्रसन्नः सन् तस्मै भक्ताय परमं पदं दत्तवान् इत्येव कथा कात्यायनार् कथा वयं चिन्तयामः शिलाखण्डेन वा भगवतः पूजा भवति इति भगवान् किं गृह्णाति इति विचित्रमेव भवति एकः पुष्पं क्षिप्तवान् भगवान् तं भस्मसात् कृतवान् कः वयं जानीमः कामदेवः कामदेवः पञ्चबाणः कामदेवः पुष्पं क्षिपति चेत् तृतीयनेत्रम् उद्घाट्य भगवान् तं भस्मीकृतवान् शिलाखण्डं क्षिपति चेत् परमपदं लभ्यते यतः पुष्पक्षेप्तुः उद्देशः अन्यः इदानीं वयं धनं स्वीकृत्य पुष्पं सर्वं प्राप्तुं शक्नुमः एव तत्र लोड् पुष्पं लभ्यते तत्र भावः नास्ति भक्तिः नास्ति मम अन्या गतिः नास्ति भगवान् स्वीकरोतु इत्युक्ते किमर्थम् अयं दृष्टान्तः उक्तः इत्युक्ते अस्माकं पूर्वमुक्तम् उद्योगः कार्यं तथा स्यात् तदपि भगवते अर्पयितुं शक्यते यद्यत् कर्म करोमि तत्तदखिलं शम्भो तव आराधनं भगवान् एव प्राप्तव्यः मम भगवत् प्राप्तिः भवेत् ईश्वरः ज्ञातव्यः साक्षात्कारः भवेत् भक्तिः भवेत् भगवद् अनुभवः भवेत् अहं किमपि कर्तुं न शक्नोमि खलु इति तापेन तत्कर्म भगवतः चरणयोः अर्पणीयम् मत्कर्म कृत् तदेव भगवान् एकादशाध्यायस्य 54तमे श्लोके वदति मत्परमः केनापि सह मम स्पर्धा नास्ति प्रमोशन् निमित्तं स्पर्धा किमपि न एतत् कार्यं मम उद्योगपूरणाय एतत् किमपि मम लक्ष्यं न अयं मम जीवनोपायः लक्ष्यं कार्यालयः वा स्थानमानादिकं वा न तदा एव बहुधा समाधानं भवति मम स्थानं न प्राप्तं योग्यं रेकग्निशन् न प्राप्तं रेकग्निशन् सर्वं भगवतः पुरतः एव मत्परमः तस्य अन्यः सुपीरियर् आफीसर् एव कोऽपि न अहमेव भगवान् वदति सङ्गवर्जितः निर्वैरः सः प्राप्नोति इति न सः प्राप्तवान् एव इति भगवान् वदति यत्र सः अस्ति तत्रैव सः पूर्णः यतः आग्रहः इच्छा स्पर्धा इत्येतस्य सङ्घातः एव मनः
नास्ति चेत् आत्मा एव अस्ति। चैतन्यानुभूतिः आत्मानुभवः एव भवति खलु। तत्र भगवान् मात्रमस्ति। अतः भगवान् ध्यानेन प्राप्यं वस्तु एव न, कर्मणा प्राप्यं वस्तु न, साधनया प्राप्यं वस्तु न, भगवान् साध्यं वस्तु एव न, तत् प्राप्यम् उत्पाद्यं वस्तु न। तर्हि कदा लभ्यते? आग्रहः यदा गतः, कामना यदा गता, मात्सर्यबुद्धिः यदा गता, अभिमानः यदा गतः, तदा अस्माकम् अनुभवमण्डलं यदस्ति तत् अखण्डम् अपरिमितं परिधिरहितं पूर्णम् आवरणरहिततया अस्माकम् अनुभवमण्डलं विकसितं तिष्ठति। मामेति पाण्डव, अन्या कापि साधना करणीया नास्ति भवता। साधनासु विद्यमानः विश्वासः अपि वेदनायै एव भवति। प्रारब्धं यत्र कुत्रापि भवतु, 24 घण्टाः अपि कार्यं करणीयं चेदपि ईश्वराय अभिमाननैवेद्यं कुर्मः तर्हि, ईश्वराय मनः अर्पयामः तर्हि भवतु भवदर्थं मम मनः। केनापि सह स्पर्धा, रागः, द्वेषः किमपि न। अहर्निशं संसारे भवति चेदपि सः संसारः निर्वाणाय भवति। 24 घण्टासु 18 घण्टाः ध्यानं कुर्वन्तः जनाः 10 वर्षेषु उत्थाय आगत्य भयङ्करे संसारे पतिताः इति बहूनाम् उदाहरणानि वयमेव दृष्टवन्तः स्मः। दोषारोपणाय न वदामि, लोके प्रयत्नेन यथा वयं वस्तूनि प्राप्नुमः तथा अध्यात्मक्षेत्रे न भवति। तस्य मार्गः एव भिन्नः। एतावान् प्रयत्नः एतावत् फलम्, एषः लोकनियमः। अध्यात्मे प्रयत्ने कृते सति अन्यत् किमपि लभ्यते। अतएव महासिद्धपुरुषाः उपदेशं कं कृतवन्तः इत्युक्ते चुम्मा इरु इति। चुम्मा इरु इत्युक्ते कार्यं विना भवतु इत्यर्थः न, निरन्तरं कर्म कुर्वन्नपि अन्तः निश्चलः भव, आग्रहरहितम् आत्मस्वरूपं भवतु, स्वस्वरूपं भवतु। बहिस्तात् भवता किमपि प्राप्तव्यं नास्ति। भिक्षुकः इव तदावश्यकम् एतदावश्यकम् इति आग्रहं त्यजतु। अनेन शरीरेण यत् कार्यं करणीयं तत् करोतु, अहर्निशं कार्यं करोतु। मनसः उपयोगः करणीयः चेत् करोतु, तदेकं केवलम् उपकरणम्। मनसा भगवान् प्राप्तुं न शक्यः, बुद्धिः उपयुज्यताम्। एते सर्वेपि मनः बुद्धिः एतत् सर्वमपि जडपदार्थाः एव। एतान् सर्वान् पदार्थान् निष्काम्यतया कुत्रापि ददाति तर्हि भवान् वास्तविकतया मुक्तः भवति। काश्चन जनान् वयं कार्यार्थं प्रेषयामः चेदेव ते अस्मान् न पीडयेत्। एवमेव भवतु भवदर्थं मम मनः इति मनः ईश्वराय अर्पणीयं। बुद्धिः ईश्वरकार्ये योजनीया। मत्कर्मकृत् मत्परमः। बहु गभीरः श्लोकः, बहु विचारणीयः अस्ति अस्मिन् श्लोकविषये। कर्म कुर्वन् भवतु, निश्चलतापि भवतु। मत्कर्मकृत् इति एतत् एक्शन् भगवान् वदति। मत्कर्मकृत् मत्परमः एतत् एक्शन् न सुम्मा इरुत्तम्, उभयमपि। निश्चलता लक्ष्यं, मम जीवनस्य लक्ष्यं भगवान् यदा भवति तदा एषा सुम्मा इति स्थितिः सम्भवति। तावत्पर्यन्तं न भवति। लक्ष्यं लोकः चेत् ध्यानं करोति चेदपि सुम्मा न भवति। हिरण्यकशिपुः ध्यानं कृतवान् एव, लक्ष्यं लोकः, प्रपञ्चप्राप्तिः। एकः जनः हिमालयं गत्वा मेडिटेशन् कृतवान्। किमर्थं कृतवान् इत्युक्ते मेडिटेशन् विषये पुस्तकमेकं लेखनीयमस्ति, अतः अहं मेडिटेशन् कृतवान्। ध्यानस्य उपयोगः किमर्थं? पुस्तकलेखनाय।
सः अपि कश्चन महान् संसारः जातः। मेडिटेशन् अपि पश्चात् संसारः भवति। कर्म मत्परतया मत्परमतया अहमेव परमः, लोकः न परमः, अहमेव परमः, अहमेव गतिः इति ज्ञात्वा निष्काम्यतया लब्धं कर्म करोतु, मद्भक्तः भवतु। अंशत्रयं भगवान् उक्तवान्, मत्कर्म कृत्, मत्परमः, मद्भक्तः। मम भक्तः भवतु भो, कामस्य भक्तः न, कामकामी बहवः कामस्य भक्ताः। मम आग्रहस्य पूरणाय भगवान् कश्चन महास्वामी, भगवान् मम कामान् पूरयितुं विद्यमानः काचित् उपदेवता। एवं न, मद्भक्तः किमपि न पृच्छति, सङ्गः केनापि सह नास्ति। तथा चेत् तस्मिन् माधुर्यं प्रवहति, माधुर्यं तस्मिन् उद्भवति, शान्तिः पूर्णता उद्भवति। तां स्थितिमेव भगवान् भक्तिः इति वदति। भक्तिः नाम एषा एव। एतत् असाध्यं कार्यम् इति कोऽपि वक्तुं न शक्नोति। भवान् युद्धसमये मारयतु अर्जुन, भवतः किमपि न भवति इति वदति। कर्मणः अधर्म धर्म विषये विचारमपि मा करोतु इति वदति भगवान्। हे, कथं मारणम् अधर्मः खलु इति चेत् तद् इदानीं भवान् मा चिन्तयतु। हे अर्जुन, यदि भवान् न मारयति तर्हि एते अत्र विद्यमानाः सन्ति खलु महाक्रूराः, अपायं कारयन्ति समाजस्य, देशस्य। भवान् उपकरणं मात्रमेव अर्जुन करोतु, मम मस्तके स्थापयित्वा करोतु इति भगवान् उक्तवान्। भवान् करोति चेत् भवान् विमुक्तः भवति, अहं ग्यारण्टी। युद्धं करणीयम् इति न, परन्तु अत्र उपायान्तरं नास्ति, अन्यः उपायः नास्ति। एतदर्थमेव प्रपञ्चशक्तिः अर्जुनं सृष्टवती। इन्द्रस्य चैतन्यम् उपयुज्य अर्जुनः निर्मापितः देवैः। किं निमित्तं? क्लोनिंग द्वारा निर्मितानि 100 जडानि सन्ति तत्र। तानि सर्वाणि लोक उपद्रव कारकाणि, तेषाम् एंटीडोट औषधम् अर्जुनः। कैंसर इव प्रवृद्धाः ते, मांसपिंड निर्मिताः एते कौरवाः। मनस्साक्षी इति एक वस्तु एव नास्ति इति विद्यमानाः जनाः। तान् विरुध्यैव देवतांश जातः अर्जुन। एतान् मारयितुं, कीमोथेरपी कर्तुं, युद्धं योग्यं वा इति प्रश्नः। इत्युक्ते एतान् अवशेषयामः तर्हि एते अन्यान् पीडयन्ति खलु। सर्वान् हे अर्जुन दाहयतु भवान्। तत्र कश्चन लाभः जातः। किमिति चेत् पश्यतु, कुरुक्षेत्र युद्धस्य लाभः कः? लोक उपद्रवकारकाणि सर्वाणि अपि आयुधानि युद्धेन विलीनानि जातानि। अर्जुनम् उपयुज्य महा अस्त्राणि आसन्, महा शस्त्राणि मात्रं न, अस्त्राणि आसन्। अर्जुनम् उपयुज्य भगवान् सर्वमपि लोपितवान्, समाजस्य हितं कृतवान्, लोकस्य कल्याणं कृतवान् भगवान्। अन्ते अर्जुनः, पश्यतु वैचित्र्यं, सर्वं कार्यं कृत्वा युद्धानन्तरम् अर्जुनः सर्वं विस्मृतवान्। महा अस्त्राणाम् उपयोगं कर्तुं, ब्रह्मशीर्षम् इत्यादीनाम् अस्त्राणाम् उपयोगं कर्तुं यः जानाति स्म, सः अन्तिमे वनवासिभिः सह युद्धं कर्तुमपि असमर्थः सन् युद्धकलामपि विस्मृत्य तथैव तिष्ठति स्म। इत्यस्य अर्थः लोककल्याणाय, लोकहिताय अर्जुनः उपकरणीकृतः। हे अर्जुन, मम हस्ते एव तव बुद्धिः।
मम हस्ते एव भवतः स्मरणं, मम हस्ते एव भवतः विस्मरणं, मत्स्मृतिर्ज्ञानम् अपोहनं च। भवान् न कर्ता, भवान् केवलम् एकम् उपकरणं भवतु। अहं कर्ता अस्मि इति भावं त्यजतु, कार्यं स्वयं चलिष्यति। एतेन कर्मण एव भवान् विमुक्तः अपि भवति। एषः एव गीतया दीयमानः कश्चन महान् सन्देशः सर्वेभ्यः। भक्तिः इत्युक्ते अस्माकं मनसि भवति पूजा लक्षार्चना इति न। समयः अस्ति चेत्, उपकरणानि सन्ति चेत् करोतु, चिन्ता नास्ति। परन्तु का नाम भक्तिः? भवन्तम् ईश्वरः यस्मिन् पङ्क्ते स्थापितवान् स्यात्, तत्रैव भवतः मुक्तेः बीजम् अस्ति इति अर्थः। निर्वाणपदम् अन्यत्र कुत्रापि नास्ति, तत्रैव अस्ति। सुलभरीत्या भगवान् उक्तवान्, सर्वैः शक्यते। मुक्तिः भवान् यत्र अस्ति तत्रैव अस्ति। मोक्षः यत्र अस्ति, अन्यं दृष्ट्वा चिन्तनेन लाभः नास्ति। तस्य जीवनं तथा अस्ति खलु, एतस्य जीवनम् एवमस्ति खलु। न, मम जीवनम् अत्र अस्ति, अत्रैव मम मुक्तिबीजमपि अस्ति। एतत् बोधयति भक्तिः, भगवद्गीता। नो चेत् किं भवति इत्युक्ते, यद् अस्माकं कार्यं नास्ति, यत्र अस्माकं स्वधर्मः नास्ति, तद् वयं स्वीकुर्मः चेत् तत्र भवति काचित् हृदयग्रन्थिः। यद् अस्वाभाविकमस्ति, यः अस्माकं स्वधर्मः नास्ति, तस्य आश्रयेण, तस्य करणेन वयं पुनरपि मुक्ताः न भवामः। स्वभावविहितं चेदेव तत् करणीयं, स्पेशलि किमपि करणीयं नास्ति। यत्र वयं स्मः तत्रैव सम्यक् नेत्रम् उद्घाट्य पश्यति चेत् भगवान् तिष्ठति इति वयं द्रष्टुं शक्नुमः। अरबिन्दो ईश्वरं नारायणं कुत्र दृष्टवान्? कारागृहे दृष्टवान्। स्वातन्त्र्यसमरेपि बहवः भगवन्तं तत्रैव दृष्टवन्तः। मुचुकुन्दः योगसाधनाः कृत्वापि ईश्वरं शयानः सन् वने दृष्टवान्। शयानं तं मुचुकुन्दम् उत्थाप्य भगवान् दर्शनं दत्तवान्। कदापि एवं दर्शनं सम्भवति? मम भगवान् एव आवश्यकः इति भावे परिवर्तनम् अयं भावः आनीतः चेत् पर्याप्तम्। अत्र एतदर्थं किञ्चित् लघु कलङ्कः अस्ति, तत् मालिन्यं निवारणीयं तावदेव। ततः अर्जुनस्य प्रश्नतः एव भक्तियोगस्य आरम्भः। इदानीं केवलं वयम् आमुखं कृतवन्तः। 11 अध्यायस्य कीदृशः सम्बन्धः, अन्तिम अद्भुतश्लोकद्वयम् अस्माभिः दृष्टं। ततः भक्तियोगस्य प्रारम्भः। वयम् अद्य केवलम् एकं श्लोकम् उक्त्वा आरम्भं कुर्मः। श्वः एतस्य अनुवर्तनं वयं करिष्यामः। अहं प्रथमां पङ्क्तिं वदामि, वयं सर्वेपि म्यूट् भूत्वा एव वक्तुं शक्नुमः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। वयं श्वः एतस्य अनुवर्तनं कुर्मः। अत्र वयं स्थगयामः। धन्यवादः। एकनिमिषः गीतं भवति, अनन्तरं गीतं भवति। ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकम् करतले वेणुः
करे कंकणम सर्वांगे सर्वांगे हरिचंदनम सुललितम कंठे च मुक्तावलिः गोपस्त्री परिवेष्टितो विजयते गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि गोपालचूडामणि हरि ओम नमस्ते महोदय। हरि ओम नमस्ते। आमां वदतु। महोदय एकः सन्देहः प्रष्टुं शक्यते वा? समयः अस्ति वा? आमां वदतु आं वदतु। महोदय भवान् एकवारं तद् रमणमहर्षेः विषयम् उक्तवान् किल, प्रत्येकं पृथक् पृथक् उपदेशाः दत्तवन्तः इति। तत्र अद्य एकविषयम् एकस्य कृते तद् पुनः एकवारं वक्तुं शक्यते वा? सम्यक् रामस्वामी इति कश्चन भक्तः आसीत्। सः निर्माण कार्यं करोति स्म। सः सर्वदा इच्छति अहं ध्यानं कुर्यां, मया ध्यानं करणीयम् इति इच्छति, परन्तु भगवान् अनुमतिं न दत्तवान्। भवतः तु ध्यानाय इदानीं नास्ति, 16 वर्षाणि यावत् भवता तु निर्माणकार्यं करणीयं। तस्य मनसि तु इच्छा आसीत् मया ध्यानं करणीयं। 16 वर्षेभ्यः परं भगवान् तम् आहूय उक्तवान्, इतः परं भवान् ध्यानं करोतु, अत्र न आगच्छतु एव इति पृथक् एकं स्थानं कल्पितवान्। सः तत्र गत्वा पृथक् उपविश्य कृतवान्। यदा यदा गिरिप्रदक्षिणं भवति भगवान् तस्मिन् मार्गे गमने केवलं तं पश्यति स्म। कालान्तरे तस्य दर्शनमपि स्थगितम्। एतस्य मनसि तु आतङ्कः जातः, भगवतः दर्शनमेव न भवति खलु इति आतङ्कः जातः। तदा सः किं कृतवान् इत्युक्ते गत्वा रोदनं कुर्वन् भगवन्तं पृष्टवान्, एवं भवान् न पश्यति एव खलु माम्। तदा भगवान् वदति, पश्यतु भवान् नास्तिकः वा? किमर्थम्? आत्मतः अन्यरूपेण विद्यमानम् एकं वस्तु द्रष्टुम् इच्छति चेदपि भवान् नास्तिकः एव। अतः भवान् भवतः स्वरूपे एव भवतु। एतदर्थमेव एतावत् कालं भवते एतावत् कार्यं दत्तम्, इतः परं भवते कार्यं नास्ति इति तस्मै उपदेशः। पुनः अन्येभ्यः भक्तेभ्यः भिन्नः उपदेशः अपि। केभ्यश्चित् एवम् उक्तवान्, भवान् मया सह एव भवतु, भवता अन्यत्र कुत्रचिदपि न गन्तव्यं, भवता अन्यत् किमपि न अध्येतव्यं, भवता यद् अधीतं तत् पर्याप्तम् इत्यपि उपदेशः। केभ्यश्चित् अध्ययनं करोतु इत्यपि उक्तम्। एवं विभिन्नेभ्यः जनेभ्यः विभिन्नाः उपदेशाः आसन्। उत्तमं महोदय। नास्तिकः इति एव तत्र पदं प्रयोगम् उत्तमम्। इदानीं स्पष्टं। धन्यवादाः। नमस्ते महोदय, अहं डॉक्टर श्यामला विजयशिवा। इदानीं प्रातःतः अहं प्रयत्नं करोमि, பட் இந்த டீம்ஸ்னால என்னால் இதில் ஜாயின் பண்ண முடியல. இப்போ தான் வேற ஒரு லிங்க் அடிச்சது ஜாயின் பண்ணேன். ஸோ இஸ் தேர் எனி யூடியூப் லிங்க் டு லிசன் யுவர் கிளாஸ் வென் டைம் பர்மிட்ஸ்? आं भगिनि, भविष्यति एव। आमां भविष्यति। तद् लिङ्क् वयं प्रेषयामः सर्वत्र। तेन द्वारा वयं what about today's class, sir? Because आमां तदपि भविष्यति, तदपि भविष्यति। भविष्यति यूट्यूब मध्ये और यूट्यूब द्वारा? आमामामाम् अद्यतन अपि भविष्यति, श्वः आरभ्य अपि भविष्यति प्रतिदिनं। and भवान् कृपया correct code or correct link please प्रेषयतु।
चिन्ता मास्तु कृपया प्रेषयतु। चिन्ता मास्तु आम् आम् आगच्छति धन्यवादः धन्यवादः आगच्छति आम् आम् धन्यवादः। अस्तु समापयामः महान् धन्यवादः श्वः मिलामः राम राम धन्यवादः महोदय। श्वः वयं सर्वे मिलामः। आमाम् समानसमये एव खलु?